श्रीगुरुभ्यो नमः। हरिः ओम्। इषे त्वा आ ऊर्जे त्वा आ वायवः स्थ उपायवैत्युप आयवः स्थ देवः हा सविता प्रेति अर्पयितो श्रेष्ठतमायेति श्रेष्ठतमाय कर्मणे एतीप्यायद्धं अग्न्याः देवभागमिति देवभागम् ऊर्जस्वतीः पयस्वतीः प्रजावतीरिति प्रजावतीः अनमीवाः यक्ष्माः मा हास्तेनः ईशत मा अघशगुं सहित्यघशगुं सः रुद्रस्य हेतिः परीति आवृणक्तो ध्रुवाः अस्मिन् गोपताविति गोपतौ स्यात् बह्वीः यजमानस्य पशून् पाहि यज्ञस्य घोषते असि प्रत्युष्टमिति प्रति उष्टं रक्षः प्रत्युष्टा इति प्रति उष्टाः अरातयः प्रेति इयम् अगात् धिषणा बर्हि अच्छ मनुना कृता स्वधयेति स्वधया आवितष्टेति वीतष्टा आते एति वहन्ति कवयः पुरस्तात् देवेभ्यः जुष्टम् इह बर्हि आसदैत्या आसदे देवानां परिशोतमिति परिसूतम् असि वर्षवृद्धमिति वर्षवृद्धम् असि देवबर्हिरिति देवबर्हि मा त्वा अन्वक मा तिर्यक पर्वते एराभ्यासम् आच्छेत्तेत्या आच्छेत्तात् एमार्षं देवबर्हिरिति देवबर्हि शतवलिशमिति शतवलिशं वीतिरोह सहस्रवलिशा इति सहस्रवलिशाः वीति वयं बृहेम पृथिव्याः सम्प्रच इति सम्प्रचः पाहि सुसम्भृतेति सुसम्भृता त्वा आसमिति भरामि अदित्यै रास्ना आसि इन्द्राण्यै सन्नहनमिति संनहनं पूषा ते ग्रन्थिं गृह्णातो सः ते मा एति स्थात् इन्द्रस्य त्वा बाहुभ्यामिति बाहुभ्याम् उद्दीयच्छ बृहस्पतेः मूर्धा हरामि उरु अन्तरिक्षम् अन्विति हि देवं गममिति देवं गमम् असि शुन्दध्वं दैव्याय कर्मणे देवयज्ञाय इति देव यज्ञायै मातरिश्वनः घर्मः असि द्यौः असि पृथिवी असि विश्वधाय इति विश्वधायः असि परमेण धाम्ना दृगोहस्व माह्वा वसूनां पवित्रम् असि शतधारमिति शतधारं वसूनां पवित्रम् असि सहस्रधारमिति सहस्रधारं हुतः स्तोकः हुतः द्रप्सः अग्नये बृहते नाकाय स्वाहा द्यावा पृथिवीभ्यामिति द्यावा पृथिवीभ्यां सा विश्वायुरिति विश्व आयुः सा विश्वविचा इति विश्वविचाः सा विश्वकर्मेति विश्वकर्मा समिति पृच्छध्वं ऋतावरीरित्यृतावरीः ऊर्मिणीः मधुमत्तमा इति मधुमते तमः मन्द्राः धनस्य सातये सोमेन त्वा एति तनच्मि इन्द्राय दधि विष्णो इति हव्यं रक्षस्व कर्मणे वां देवेभ्यः शकेयं वेशाय त्वा प्रत्युष्टमिति प्रति उष्टं रक्षः प्रत्युष्टा इति प्रति उष्टाः अरातयः धूः असि धूर्व धूर्वं तं यः अस्मान् धूर्वति तं धूर्व यं वयं धूर्वामः त्वं देवानाम् असि सस्तितममिति सस्तितमं पप्रितममिति पप्रीतमं जुष्टतममिति जुष्टातमं वह्नितममिति वह्नितमं देवहूतममिति देवहूतमम् अकृतम् असि हविर्धानमिति हविः धानं दृगोहस्व माह्वा मित्रस्य त्वा चक्षुषा प्रेति ईक्षे मा भेः मा समिति विक्षा मा त्वा हिगुंसिषम् उरु वाताय देवस्य त्वा सवितुः प्रसव इति प्रसवे अश्विनोः बाहुभ्यामिति बाहुभ्यां पूष्णः हस्ताभ्याम् अग्नये जुष्टं निरिति पपामि अग्नि सोमा आभ्यामित्यग्नि सोमा आभ्याम् इदं देवानाम् इदम् ऊनः सह स्फात्यै त्वा न अरात्यै स्वः अभिवीति खेशं वैश्वानरं ज्योतिः दृगुंहन्तां दुर्याः द्यावा पृथिव्योरिति द्यावा पृथिव्योः उरु अन्तरिक्षम् अन्विति हि अदित्याः त्वा उपस्थैत्युपस्थे साधयामि अग्ने हव्यं रक्षस्व देवः वः सविता उदिति प्रणतो अच्छिद्रेण देवः वः सविता उदिति प्नातो अच्छिद्रेण पवित्रेण वसोः सूर्यस्य रश्मिभिरिति रश्मिभिः आपः देवीः अग्रे पुवैत्यग्रे पुवः अग्रे गुवैत्यग्रे गुवः अग्रे इमं यज्ञं नयत अग्रे यज्ञपतिमिति यज्ञपतिं धत्त युष्मान् इन्द्रः अवृणीत वृत्रतोर्य इति वृत्रतोर्ये यूयम् इन्द्रम् अवृणीध्वं वृत्रतोर्य इति वृत्रतोर्ये प्रोक्षिता इति प्रोक्षिताः स्थ अग्नये वः जुष्टं प्रेति उक्षामि अग्निशोमा आभ्यामित्यग्नि सोमा आभ्यां शुन्धध्वं दैव्याय कर्मणे देवयज्ञाय इति देव यज्ञायै अवधूतमित्यवधूतं रक्षः अवधूता इत्यवधूताः अरातयः आदित्याः तुग असि प्रतीति त्वा
पृथिवी वेत्तो अधिशवनमित्यधे सवनम् असि वानस्पत्यं प्रतीति त्वा आदित्याः चुके वेत्तो अग्नेः तनोः असि वाचः विसर्जनमिति विसर्जनं देववीतये इति देववीतये त्वा गृह्णामि अद्रिः असि वानस्पत्यः सः इदं देवेभ्यः हव्यं सुषमीति सुषमी शमिष्व इशम् एति वद ऊर्जम् एति वद द्युमदिति द्युमत् वदत वयं सङ्घातमिति सङ्घातं ज्येष्म वर्षवृद्धमिति वर्षवृद्धम् असि प्रतीति त्वा वर्षवृद्धमिति वर्षवृद्धं वेत्तो परापूतमिति परा आपूतं रक्षः परापूता इति परा आपूताः अरातयः रक्षसां भागः असि वायुः वावीति व्यक्तो देवः वः सविता हिरण्यपाणिरिति हिरण्यपाणिः प्रीति गृह्णातो अवधूतमित्यवधूतं रक्षः अवधूता इत्यवधूताः अरातयः आदित्याः त्वक् असि प्रीति त्वा पृथिवी वेत्तो दिवः स्कम्भनिः असि प्रीति त्वा आदित्याः त्वक् वेत्तो धिषणा असि पर्वत्या प्रतीति त्वा दिवः स्कम्भनिः वेत्तो धिषणा असि पार्वतीयी प्रतीति त्वा पर्वतिः वेत्तो देवस्य त्वा सवितुः प्रसव इति प्रसवे अश्विनोः बाहुभ्यामिति बाहोभ्यां पूष्णः हस्ताभ्याम् अधीति वपामि धान्यम् असि धिनुः देवान् प्राणायेति प्राणाय त्वा अपानायेत्यप अनाय त्वा व्यानायेति वि अनाय त्वा दीर्घाम् अनु अन्विति प्रसिद्धिमिति प्रासिद्धिम् आयुषे धां देवः वः सविता हिरण्यपाणिरिति हिरण्यपाणिः प्रीति गृह्णातो दृष्टिः अस्य ब्रह्म इच्छा अपेति अग्नेः अग्निम् आमादमित्याम अदं जहि निरिति क्रब्जादमिति क्रब्ज अदं सेध एति देवयजमिति देवयजं वः निर्दग्धमिति निः दग्धं रक्षः निर्दग्धा इति निः दग्धाः अरातयः ध्रुवम् असि पृथिवीं दृगुंह आयुः दृगुंह प्रदामिति प्रजां दृगुंह स जातानिति स जातान् अस्मै यजमानाय परीति ऊह धर्त्रम् असि अन्तरिक्षं दृगुंह प्राणमिति प्राणं दृगुंह अपानमित्यप अनं दृगुंह स जातानिति स जातान् अस्मै यजमानाय परीति ऊह धरुणम् असि दिवं दृगुंह चक्षुः दृगुंह श्रोत्रं दृगुंह स जातानिति स जातान् अस्मै यजमानाय परीति ऊह धर्म सीदृशः दृगुंह योनिं दृगुंह प्रदामिति प्रजां दृगुंह स जातानिति स जातान् अस्मै यजमानाय परीति ऊह चितः स्थ प्रदामिति प्रजाम् अस्मै रयिम् अस्मै स जातानिति स जातान् अस्मै यजमानाय परीति ऊह भृगूणाम् अङ्गिरसां तपसा तप्यध्वं यानि घर्मे कपालानि उपचिन्वन्तीत्युपचिन्वन्ति वेधसः पूष्णः तानि अपीति व्रते इन्द्रवायु इति इन्द्रवायु वीति मुञ्चताम् समिति वपामि समिति आपः अद्भिरित्यतेभिः अग्मत समिति ओषधयः रसेन समिति रेवतीः जगतेभिः मधुमतीरिति मधुमतीः मधुमतीभिरिति मधुमतीभिः सर्जद्धम् अद्भिरित्यतेभ्यः परीति प्रजाता इति प्रजाताः स्थ समिति अद्भिरित्यतेभिः पृच्छध्वं जनयत्यै त्वा समिति योमि अग्नये त्वा अग्निशोमा आभ्यामित्यग्नि सोमा आभ्यां मखस्य शिरः असि घर्मः असि विश्वायुरिति विश्व आयुः उरु प्रथस्व उरुते यज्ञपतिरिति यज्ञापतिः प्रथतां त्वचं गृह्णीष्व अन्तरितमित्यन्तः इदं रक्षः अन्तरिता इत्यन्तः इतः अरातयः रक्षसां भागः असि वायुः वः वीति विनक्तो देवः वः सविता हिरण्यपाणिरिति हिरण्यपाणिः प्रतीति गृह्णातो एति ददे इन्द्रस्य त्वा बाहो असि दक्षिणः सहस्रभट्टिरिति सहस्रभट्टिः एति ददे इन्द्रस्य बाहो असि दक्षिणः सहस्रभट्टिरिति सहस्रभट्टिः शततेजा इति शततेजाः वायुः असि तिग्मतेजा इति तिग्मतेजाः पृथिवी देवयजनीति देवयजनी ओषध्याः ते मूलं माहिगुंसिषम् अपहत इत्यपहतः अररोः पृथिव्यै व्रजं गच्छ गोस्थानमिति गोस्थानं वर्षतो ते द्यौः बधान देव सवितः परमस्यां परावतीति परावती शतेन पाशैः यः अस्मान् द्वेष्टि यं च वयं विष्मः तम् अतः मा मौक अपहत इत्यपहतः अररोः पृथिव्यै देवयजन्या इति देवयजन्यै व्रजं गच्छ गोस्थानमिति गोस्थानं वर्षतो ते द्यौः बधान देव सवितः परमस्यां परावतीति परावती शतेन पाशैः यः अस्मान् द्वेष्टि यं च वयं विष्मः तम् अतः मा मौक अपहत इत्यपहतः अररोः पृथिव्याः अदेवयजनैत्यदेवयजनः व्रजं गच्छ गोस्थानमिति गोस्थानं वर्षतो ते द्यौः बधान देव सवितः परमस्यां परावतीति परावती शतेन पाशैः यः अस्मान् द्वेष्टि यं
च वयं दिष्मः तम् अतः मा मोक अररुहूते दिवं मास्कान् वसवः त्वापरीति गृह्णन्तो गायत्रेण छन्दसा रुद्राः त्वापरीति गृह्णन्तो त्रैष्टुभेन छन्दसा आदित्याः त्वापरीति गृह्णन्तो जागतेन छन्दसा देवस्य सवितुः सवे कर्म कृण्वन्ति वेधसः ऋतम् असि ऋतसदनमित्यृतसदनम् असि ऋतश्रीर्त्यश्रीः असि धाः असि सुधेति स्वधा असि उर्वी च असि वस्वी च असि पुरा क्रूरस्य विसृपैति विसृपः वीरप्शिन्निति वीरप्शिन् उदादायेत्युते आदाय पृथिवीं जीरदानरिति जीरादानः याम् ऐरयन् चन्द्रमसि स्वधाभिरिति स्वधाभिः तां धीरासा अनुदृश्येत्यनो दृश्य इजं ते समिति पपामि समिति आपः अद्भिर्च्यतेभिः अग्मता समिति ओषधयः रसेन समिति रेवतीः जगतिभिः मधुमतीर्ति मधुमतीः मधुमतीभिर्ति मधुमतीभिः सज्जध्वम् अद्भिर्च्युतेभ्यः प्रीति प्रजाता इति प्रजाताः स्था समिति अद्भिर्च्यतेभिः प्रत्यध्वम् जनयत्यै त्वा समिति यौमि अग्नये त्वा अग्नि सोमा आभ्यामित्यग्नि सोमा आभ्यां मखस्य शिरः असि घर्मः असि विश्वायुरिति विश्व आयुः उरु प्रथस्व उरुते यज्ञपतिरिति यज्ञापतिः प्रथता आप्तशं गृह्णेष्व अन्तरितमित्यन्तः इदं रक्षः अन्तरिता इत्यन्तः इराः अरातयः देवः त्वा सविता शपयितो वरिशिष्ठे अधीति नागे अग्निः ते तनुवं मा अदीति धाक अग्ने हव्यं रक्षस्व समिति ब्रह्मणा पृच्छस्व एकताय स्वाहा आद्विताय स्वाहा आत्रिताय स्वाहा प्रत्युष्टमिति प्रति उष्टं रक्षः प्रत्युष्टा इति प्रति उष्टाः अरातयः अग्नेः वहाते जिष्ठेन तेजसा निरति तपामि गोष्ठमिति गोस्थं मा निरति मृक्षं वाजनं ता सपत्नसाहमिति सपत्नसाहं समिति मार्च्मि वाचं प्राणमिति प्राणं चक्षुः श्रोत्रं प्रजामिति प्रजां मानिं योनिं मा निरति मृक्षं एति प्यायं तां प्रजामिति प्रजां योनिं मा निरति मृक्षं एति प्यायन् वाजिनीं त्वा सपत्नसाहीमिति सपत्नसाहीं समिति मार्च्मि वाचं प्राणमिति प्राणं चक्षुः श्रोत्रं प्रजामिति प्रजां योनिं मा निरति मृक्षं वाजिनीं त्वा सपत्नसाहीमिति सपत्नसाहीं समिति मार्च्मि वाशासाने इत्याशासानासौ मनसं प्रजामिति प्रजां सौभाग्यं तनोम् अग्नेः अनुव्रतेत्यनुव्रताः भूत्वा समिति नह्ये सुकृताय इति सुकृताय कं सुप्रजस इति सुप्रजसः त्वा वयं सुपत्नी इति सुपत्नीः उभेति प्रत्युष्टमिति प्रति उष्टं रक्षः प्रत्युष्टा इति प्रति उष्टाः अरातयः अग्नेः वहाते जिष्ठे तेजसा निरति तपामि गोष्ठमिति गोस्थं मा निरति मृक्षं वाजिनं त्वा सपत्नसाहमिति सपत्नसाहं समिति मार्च्मि वाचं प्राणमिति प्राणं चक्षुः श्रोत्रं प्रजामिति प्रजां योनिं मा निरति मृक्षं वाजिनीं त्वा सपत्नसाहीमिति सपत्नसाहीं समिति मार्च्मि आशासाने इत्याशासानासौ मनसं प्रजामिति प्रजां सौभाग्यं तनोम् अग्नेः अनुव्रतेत्यनुव्रताः भूत्वा समिति नह्ये सुकृताय इति सुकृताय कं सुप्रजस इति सुप्रजसः त्वा वयं सुपत्नी सुपत्नीः उभेति सेदिम अग्नेः सपत्नदम्भनमिति सपत्नदम्भनम् अदब्धासः अदाभ्यम् इमं वीति स्यामि वरुणस्य पाशं यम् अबध्नीत सविता सुकेत इति सुकेतः धातुः च यो नो सुकृतस्य इति सुकृतस्य लोके स्योनं सह पत्या करोमि समिति आयुषा समिति प्रजयति प्राजय समिति अग्ने वर्चसा पुनः समिति पत्नी पत्या अहं गच्छे समिति आत्मा तनुवा मम महीनां पयः असि ओढधीनां रसः तस्य ते अक्षीयमाणस्य निरति वपामि महीनां पयः असि ओढधीनां सेदिम अग्ने सपत्नदम्भनमिति सपत्नदम्भनम् अदब्धासा अदाभ्यम् इमं वीति स्यामि वरुणस्य पाशं यम् अबध्नीत सविता सुकेत इति सुकेतः धातुः च यो नो सुकृतस्य इति सुकृतस्य लोके स्योनं मे सह पत्या करोमि समिति आयुषा समिति प्रजयति प्राजय समिति अग्ने वर्चसा पुनः समिति पत्नी पत्या अहं गच्छे समिति आत्मा तनुवा मम महीनां पयः असि ओढधीनां रसः तस्य ते अक्षीयमाणस्य निरति वपामि महीनां पयः असि ओढधीनां रसः अदब्धेन त्वा चक्षुष अवेति ईक्षे सुप्रदास्त्वाय सुप्रदाः त्वाय तेजः असि तेजः अनुप्रेति अग्निः ते तेजः मा वीति नैते अग्नेः जिह्वा असि सुभोरिसुभोः देवानां धाम्ने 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 देवेभ्यः यजुषे यजुषे इति यजुषे यजुषे भव शुक्रम् असि ज्योतिः असि तेजः असि देवः वः सविता उदिति पुनोतो अच्छिद्रेण पवित्रेण वसोः सूर्यस्य रश्मिभिरिति रश्मिभिः शुक्रं त्वा शुक्राय धाम्ने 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 देवेभ्यः यजुषे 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 गृह्णामि कृष्णः असि
ज्योतिषी त्वा ज्योतिषी अर्चिषी धाम्ने धाम्ने इति धाम्ने धाम्ने देवेभ्यः यजुषे गृह्णामि कृष्णः असि आखरेष्ठ इत्याखरे स्था अग्नये त्वा स्वाहा वेदिः असि बर्हिषे त्वा स्वाहा बर्हिः असि सृग्भेजुसृगेभ्यः त्वा स्वाहा दिवे त्वा अन्तरिक्षाय त्वा पृथिव्यै त्वा स्वधेति स्वधा पितृभ्यैति पितरेभ्यः ऊर्क भव बर्हिषद्भ्यैति बर्हिषतेभ्यः ऊर्जा पृथिवीं गच्छदा विष्णोः स्तोभः असि ऊर्णामृतसमित्योर्णामृतसं त्वास्तनामि स्वासस्थमिति सो आसस्थं देवेभ्यः गन्धर्वः असि विश्वावसुरिति विश्वावसुः विश्वस्माद् ईशदः यजमानस्य परिधिरिति परिधिः इडः ईडितः इन्द्रस्य बाहुः असि दक्षिणः यजमानस्य परिधिरिति परिधिः इडः ईडितः मित्रावरुणाविति मित्रावरुणो त्वा उत्तरत इत्युते तरतः परीति धत्तां ध्रुवेण धर्मणा यजमानस्य परिधिरिति परिधिः इडः ईडितः सूर्यः त्वा पुरस्तात् बातोकस्याः चिते अभिषस्त्या इत्यभिषस्त्याः वीतिहोत्रमिति वीतिहोत्रं त्वा कवे द्युमन्तमिति द्योमन्तं समिति इति महे अग्ने बृहन्तम् अध्वरे विषः यन्त्रे इति स्थः वसूनां रुद्राणाम् आदित्यानां सदसि सीदजुहुः उपभृदित्युपभृत् ध्रुवा असि घृताचि नाम्ना प्रियेण नाम्ना प्रिये सदसि सीद एताः अस्दन्ने सुकृतस्येति सुकृतस्य लोकेताः विष्णो इति पाहि पाहि यज्ञं पाहि यज्ञपतिमिति यज्ञापतिं पाहि मां यज्ञनीयमिति यज्ञानीयम् भुवनम् असीवीति पृथस्व अग्ने यष्टः इदं नमः जुहु एति हि अग्निः त्वा आह्वयति देवयज्ञाय इति देवयज्ञाय उपभृदित्युपभृत् एति हि देवः त्वा सविता आह्वयति देवयज्ञाय इति देवयज्ञाय अग्ना विष्णो इत्यग्ना विष्णो मा वाम् अवेति कृमिषं वीति जहात्वा मा समिति ताप्तं लोकं मे लोककृताविति लोककृतो कृणतं विष्णोः स्थानम् असि इतः इन्द्रः अकृणोते वीर्याणि समारभ्येति समारभ्य ऊर्ध्वा अध्वरः दिविस्पृशमिति दिविस्पृशम् अकृतः यज्ञः यज्ञपतेरिति यज्ञापतेः इन्द्रावाणिति इन्द्रावाण स्वाहा बृहत् भाः पाहि मा अग्ने दुश्चरितादिदुः चरितात् एति मा सुचरित इति सुचरिते भजामखस्य शिरः असि समिति ज्योतिषा ज्योतिः अङ्क्ताः वादस्य मा प्रसवेणेति प्रसवेण ग्राभेणेति ग्राभेण उदिति अग्रभीत् अथ समत्नान् इन्द्रः मे निग्राभेणेति निग्राभेण अधरान् अकः उद्ग्राभमित्युते ग्राभं च निग्राभमिति निग्राभं च ब्रह्म देवाः वियुधं अथ समत्नान् इन्द्राग्नि इति इन्द्र अग्नि मे विशोचीनान् वीति अस्यतां वसुभ्यैति वसुभ्यः त्वा रुद्रेभ्यः त्वा आदित्येभ्यः त्वा अग्नं गृहाणाः वियं तो वयः प्रजामिति प्रजां योनिं मा निरति वृक्षम् एति प्यायं ताम् आपः औषधयः मरुतां प्रषदयः स्थादिवं गच्छा ततः नः वृष्टिम् एति ईर्य आयुष्पा इत्यायुपाः अग्ने असि आयुः मे पाहि चक्षुष्पा इति चक्षोपाः असि चक्षो मे पाहि ध्रुवा असि यं परिधिमिति परिधिं परिधत्था इति चक्षुष्पा अग्ने चक्षुर्मे चक्षुर् चक्षोपाग्ने असि चक्षुः मे पाहि ध्रुवा असि यं परिधिमिति परिधिं परिधत्था इति परिधत्थाः अग्ने देवपणिभिरिति पणिभिः वीयमाणः तं ते एतम् अन्विति जोषं भरामि न इति एषः त्वते अपचेतिकाता इत्यपचेतिकाते यज्ञस्य पाथः उपासमिति इदं सग्स्रावभागा इति सग्स्रावभागाः स्थ इषाः बृहन्तः प्रस्तरेष्ठा इति प्रस्तरे स्थाः बर्हिषते इति बर्हिस्तः च देवाः इमां वाचम् अभीति विश्वे गृणन्तः आसद्येत्यासद्य अस्मिन् बर्हिषीमादिगद्धम् अग्नेः वाम् अपन्नग्रहस्येत्यपन्नग्रहस्य सदसि साधयामि सुम्नाय सुम्निनी सुम्ने मा दत्तं धुरि धुर्यो उपातम् अग्ने दब्धायो इत्यदब्ध आयो अशीततनो इत्यशीततनो पाहि मा अद्य दिवः पाहि प्रसित्याय प्रासित्ये पाहि दुरिष्ट्यादिदुः इष्ट्ये पाहि दुरत्मन्यादिदुः अद्मन्ये पाहि दुश्चरितादिदुः चरितात् अविषं नः पितुं कृणो सुश्रुते सुसुत आयोनिं स्वाहा देवाः गातुविदैति गातुविदः गातुं विद्वा गातुम् इति मनसा पते इमं नः देव देवेशो यज्ञं स्वाहा वाची स्वाहा वाते एथः उभावामिन्द्राग्नि इति इन्द्र अग्नि आहुवध्यै उभाराधसः सह मादिगध्यै उभा दातारौ इषा मृगीणाम् उभावाजस्य सातिके हुवे वाम् अश्रवं हि भूरिदावत्तरेति भूरिदावतेतरा वां विजामातुरिति बीजामातुः उत वाघस्यालात् अथ सोमस्य प्रयतीति प्रायति युवभ्यामिति युवाभ्याम् इन्द्रा आग्नि इति इन्द्र अग्नि स्त्वं जनयामि नब्जम् इन्द्रा आग्नि इति इन्द्र अग्नि नमतिं पुरः दासपत्नीरिति दासापत्नी धूर्णतं साकम् एकेन कर्मणा शुचिं नोस्तमं नवजातमिति नवजातम् अद्य इन्द्रा आग्नेति इन्द्र अग्नि वृत्रहणेति वृत्रहण शेथाम् उभा हि वां सुहवेति सुहवा जोहवीमि ता वाजं सद्यः उषते धेष्ठ वयम् ऊत्वा पथा पतेऽर्थं न वाजसातिके इति वाजसातिके धिये पोषन् अयुज्मिः पथस्पथ इति पथा पथा परिपदिं परिपदिं वचस्या कामेन
पचस्या कामेन कृतः अभीति आनटे अर्कं सः नः रासते शुरुधः चन्द्राग्रायति चन्द्र अग्रः धियं धियमिति धियं धियं श्रीधाते प्रेति पूषा क्षेत्रस्यापतिना वयं हितेन इव जगामसि गाम् अश्वं पोषयित्नो एति सः नः मृडाति ईदृशे क्षेत्रस्यापते मधुमन्तमिति मधुमन्तम् ऊर्मिं धेनुः इव पयः अस्मासु धुक्ष्व मधुश्च्युतमिति मधुश्च्युतं घृतम् इव सुभूतमिति सुभूतं मृतस्य नः पतयः मडिगन्तो अग्ने नय सुपथेति सुपथ आराये अस्मान् विश्वानि देव विघ्नानि विद्वान् युयोधि अस्मत् जुहोराणं येनः भूयिष्ठां ते नमो उक्तिमिति नमः उक्तिं विधेम एति देवानाम् अभीति पन्थाम् अगन्म यदि शक्नमाम तद् अन्विति प्रवोढमिति प्रवोढम् अग्निः विद्वान् सः यजात् सः इति होता सः अध्वरान् सः ऋतून् कल्पयाति यत् वाहिष्ठं तद् अग्नये बृहद् अर्च विभावसो इति विभावसो महिषी इव तुदयरीः तुदय वाजाः उदिति ईरते अग्ने त्वं पार्यणभ्यः अस्मान् स्वस्ति भृति स्वस्तिभिः अदिति दुर्गाणि जिदुहोगानि विश्वा आपोः च पृथ्वी बहुला नः उर्वी भवतोकाय तनयाय शं योः त्वम् अग्ने व्रतपाय व्रतपाः असि देवः एति मर्त्येषु आ त्वं यज्ञेषु ईड्यः यते वः वयं प्रमिनामेति प्रमिनाम व्रतानि विदुषां देवाः अविदुष्टरासैत्यविदुहोतरासः अग्निः तदे विश्वं येति पुनाति विद्वान् येभिः देवान् ऋतुभिर्तिथोभिः कल्पयाति इषेत्वा कल्पयाति हरिः ओम्।